श्री दुर्गा देवी कवचम श्री गणेशाय नमः। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचम सर्वसिद्धिदं पठित्वा पाठयित्वा च नरो मुच्येत संकटात् अज्ञात्वा कवचम देवी दुर्गा मंत्रम च यो जपेत् स नाप्रोति फलम तस्य परम च नरकं व्रजेत् इदं गुह्यतम देवी कवचम तव कथ्यते गोपनीयं प्रयत्नेन सावधानवधारय। उमा देवी शिरः पातु ललाटे शूलधारिणी चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी सुगंधा नासिके पातु वदनं सर्वधारिणी जिह्वां च चंडिका देवी ग्रीवां सौभद्रिका तथा अशोकवासिनी चेतो दबाहु वज्रधारिणी कंठं पातु महावाणी जगन्माता स्तनद्वयं हृदयं ललिता देवी उदरं सिंहवाहिनी कटिं भगवती देवी दावूरु विंध्यवासिनी महाबला च जंगे दे पादो भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोस्तुते। इत्येतत् कवचम देवी महाविद्या फलप्रद यः पठेत् प्रातरुत्थाय सहि तीर्थ फलम लभेत् यो नश्येत् कवचम देहे तस्य विघ्नं न क्वचित् भूत प्रेत पिशाचेभ्यो भयं तस्य न विद्यते। शृणु देवी प्रवक्ष्यामि कवचम सर्वसिद्धिदं पठित्वा पाठयित्वा च नरो मुच्येत संकटात् अज्ञात्वा कवचम देवी दुर्गा मंत्रम च यो जपेत् स नाप्रोति फलम तस्य परम च नरकं व्रजेत् इदं गुह्यतम देवी कवचम तव कथ्यते गोपनीयं प्रयत्नेन सावधानवधारय। उमा देवी शिरः पातु ललाटे शूलधारिणी चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी सुगंधा नासिके पातु वदनं सर्वधारिणी जिह्वां च चंडिका देवी ग्रीवां सौभद्रिका तथा अशोकवासिनी चेतो दबाहु वज्रधारिणी कंठं पातु महावाणी जगन्माता स्तनद्वयं हृदयं ललिता देवी उदरं सिंहवाहिनी कटिं भगवती देवी दावूरु विंध्यवासिनी महाबला च जंगे दे पादो भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोस्तुते। इत्येतत् कवचम देवी महाविद्या फलप्रद यः पठेत् प्रातरुत्थाय सहि तीर्थ फलम लभेत् यो नश्येत् कवचम देहे तस्य विघ्नं न क्वचित् भूत प्रेत पिशाचेभ्यो भयं तस्य न विद्यते। शृणु देवी प्रवक्ष्यामि कवचम सर्वसिद्धिदं पठित्वा पाठयित्वा च नरो मुच्येत संकटात् अज्ञात्वा कवचम देवी दुर्गा मंत्रम च यो जपेत् स नाप्रोति फलम तस्य परम च नरकं व्रजेत् इदं गुह्यतम देवी कवचम तव कथ्यते गोपनीयं प्रयत्नेन सावधानवधारय। उमा देवी शिरः पातु ललाटे शूलधारिणी चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी सुगंधा नासिके पातु वदनं सर्वधारिणी जिह्वां च चंडिका देवी ग्रीवां सौभद्रिका तथा अशोकवासिनी चेतो दबाहु वज्रधारिणी कंठं पातु महावाणी जगन्माता स्तनद्वयं हृदयं ललिता देवी उदरं सिंहवाहिनी कटिं भगवती देवी दावूरु विंध्यवासिनी महाबला च जंगे दे पादो भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु
दुर्गे देवी नमोस्तुते इत्येतत् कवचम् देवी महाविद्या फलप्रद। यः पठेत् प्रातरुत्थाय स हि तीर्थ फलम् लभेत्। यो नश्येत् कवचम् देहे तस्य विघ्नम् न क्वचित्। भूत प्रेत पिशाचेभ्यो भयम् तस्य न विद्यते। शृणु देवी प्रवक्ष्यामि कवचम् सर्वसिद्धिदम्। पठित्वा पाठयित्वा च नरो मुच्येत संकटात्। अज्ञात्वा कवचम् देवी दुर्गा मंत्रम् च यो जपेत् स नाप्नोति फलम् तस्य परम् च नरकम् व्रजेत्। इदम् गुह्यतम् देवी कवचम् तव कथ्यते। गोपनीयम् प्रयत्नेन सावधानवधारय। उमा देवी शिरः पातु ललाटे शूलधारिणी। चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी। सुगंधा नासिके पातु वदनम् सर्वधारिणी। जिह्वाम् च चण्डिका देवी ग्रीवाम् सौभद्रिका तथा अशोकवासिनी। चेतो दौबाहु वज्रधारिणी। कंठम् पातु महावाणी जगन्माता स्तनद्वयम्। हृदयम् ललिता देवी उदरम् सिंहवाहिनी। कटिम् भगवती देवी दावूरु विंध्यवासिनी। महाबला च जंगेदे पादो भूतलवासिनी। एवं स्थितासि देवी त्वम् त्रैलोक्ये रक्षणात्मिका। रक्ष माम् सर्वगात्रेषु दुर्गे देवी नमोस्तुते। इत्येतत् कवचम् देवी महाविद्या फलप्रद। यः पठेत् प्रातरुत्थाय स हि तीर्थ फलम् लभेत्। यो नश्येत् कवचम् देहे तस्य विघ्नम् न क्वचित्। भूत प्रेत पिशाचेभ्यो भयम् तस्य न विद्यते। शृणु देवी प्रवक्ष्यामि कवचम् सर्वसिद्धिदम्। पठित्वा पाठयित्वा च नरो मुच्येत संकटात्। अज्ञात्वा कवचम् देवी दुर्गा मंत्रम् च यो जपेत् स नाप्नोति फलम् तस्य परम् च नरकम् व्रजेत्। इदम् गुह्यतम् देवी कवचम् तव कथ्यते। गोपनीयम् प्रयत्नेन सावधानवधारय। उमा देवी शिरः पातु ललाटे शूलधारिणी। चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी। सुगंधा नासिके पातु वदनम् सर्वधारिणी। जिह्वाम् च चण्डिका देवी ग्रीवाम् सौभद्रिका तथा अशोकवासिनी। चेतो दौबाहु वज्रधारिणी। कंठम् पातु महावाणी जगन्माता स्तनद्वयम्। हृदयम् ललिता देवी उदरम् सिंहवाहिनी। कटिम् भगवती देवी दावूरु विंध्यवासिनी। महाबला च जंगेदे पादो भूतलवासिनी। एवं स्थितासि देवी त्वम् त्रैलोक्ये रक्षणात्मिका। रक्ष माम् सर्वगात्रेषु दुर्गे देवी नमोस्तुते। इत्येतत् कवचम् देवी महाविद्या फलप्रद। यः पठेत् प्रातरुत्थाय स हि तीर्थ फलम् लभेत्। यो नश्येत् कवचम् देहे तस्य विघ्नम् न क्वचित्। भूत प्रेत पिशाचेभ्यो भयम् तस्य न विद्यते। शृणु देवी प्रवक्ष्यामि कवचम् सर्वसिद्धिदम्। पठित्वा पाठयित्वा च नरो मुच्येत संकटात्। अज्ञात्वा कवचम् देवी दुर्गा मंत्रम् च यो जपेत् स नाप्नोति फलम् तस्य परम् च नरकम् व्रजेत्। इदम् गुह्यतम् देवी कवचम् तव कथ्यते। गोपनीयम् प्रयत्नेन सावधानवधारय। उमा देवी शिरः पातु ललाटे शूलधारिणी। चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी। सुगंधा नासिके पातु वदनम् सर्वधारिणी। जिह्वाम् च चण्डिका देवी ग्रीवाम् सौभद्रिका तथा अशोकवासिनी। चेतो दौबाहु वज्रधारिणी। कंठम् पातु महावाणी जगन्माता स्तनद्वयम्। हृदयम् ललिता देवी उदरम् सिंहवाहिनी। कटिम् भगवती देवी दावूरु विंध्यवासिनी।
महाबला च जंगे दे पादो भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोस्तुते इत्येतत् कवचम् देवी महाविद्या फलप्रद यः पठेत् प्रातरुत्थाय स हि तीर्थ फलम् लभेत् यो नश्येत् कवचम् देहे तस्य विघ्नम् न क्वचित् भूत प्रेत पिशाचेभ्यो भयं तस्य न विद्यते शृणु देवी प्रवक्ष्यामि कवचम् सर्वसिद्धिदम् पठित्वा पाठयित्वा च नरो मुच्येत संकटात् अज्ञात्वा कवचम् देवी दुर्गा मंत्रम् च यो जपेत् स नाप्नोति फलम् तस्य परम् च नरकम् व्रजेत् इदम् गुह्यतम् देवी कवचम् तव कथ्यते गोपनीयम् प्रयत्नेन सावधानवधारय उमा देवी शिरः पातु ललाटे शूलधारिणी चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी सुगंधा नासिके पातु वदनम् सर्वधारिणी जिह्वाम् च चंडिका देवी ग्रीवाम् सौभद्रिका तथा अशोकवासिनी चेतो दौबाहु वज्रधारिणी कंठम् पातु महावाणी जगन्माता स्तनद्वयम् हृदयम् ललिता देवी उदरम् सिंहवाहिनी कटिम् भगवती देवी दावूरु विंध्यवासिनी महाबला च जंगे दे पादो भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोस्तुते इत्येतत् कवचम् देवी महाविद्या फलप्रद यः पठेत् प्रातरुत्थाय स हि तीर्थ फलम् लभेत् यो नश्येत् कवचम् देहे तस्य विघ्नम् न क्वचित् भूत प्रेत पिशाचेभ्यो भयं तस्य न विद्यते शृणु देवी प्रवक्ष्यामि कवचम् सर्वसिद्धिदम् पठित्वा पाठयित्वा च नरो मुच्येत संकटात् अज्ञात्वा कवचम् देवी दुर्गा मंत्रम् च यो जपेत् स नाप्नोति फलम् तस्य परम् च नरकम् व्रजेत् इदम् गुह्यतम् देवी कवचम् तव कथ्यते गोपनीयम् प्रयत्नेन सावधानवधारय उमा देवी शिरः पातु ललाटे शूलधारिणी चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी सुगंधा नासिके पातु वदनम् सर्वधारिणी जिह्वाम् च चंडिका देवी ग्रीवाम् सौभद्रिका तथा अशोकवासिनी चेतो दौबाहु वज्रधारिणी कंठम् पातु महावाणी जगन्माता स्तनद्वयम् हृदयम् ललिता देवी उदरम् सिंहवाहिनी कटिम् भगवती देवी दावूरु विंध्यवासिनी महाबला च जंगे दे पादो भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोस्तुते इत्येतत् कवचम् देवी महाविद्या फलप्रद यः पठेत् प्रातरुत्थाय स हि तीर्थ फलम् लभेत् यो नश्येत् कवचम् देहे तस्य विघ्नम् न क्वचित् भूत प्रेत पिशाचेभ्यो भयं तस्य न विद्यते शृणु देवी प्रवक्ष्यामि कवचम् सर्वसिद्धिदम् पठित्वा पाठयित्वा च नरो मुच्येत संकटात् अज्ञात्वा कवचम् देवी दुर्गा मंत्रम् च यो जपेत् स नाप्नोति फलम् तस्य परम् च नरकम् व्रजेत् इदम् गुह्यतम् देवी कवचम् तव कथ्यते गोपनीयम् प्रयत्नेन सावधानवधारय उमा देवी शिरः पातु ललाटे शूलधारिणी चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी सुगंधा नासिके पातु वदनम् सर्वधारिणी जिह्वाम् च चंडिका देवी ग्रीवाम् सौभद्रिका तथा अशोकवासिनी चेतो दौबाहु वज्रधारिणी
कंठं पातु महावाणी जगन माता स्तनद्वयं हृदयं ललिता देवी उदरं सिंहवाहिनी कटिं भगवती देवी दावूरु विंध्यवासिनी महाबला च जंगे दे पादो भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोस्तुते इत्येतत् कवचम् देवी महाविद्या फलप्रद यः पठेत् प्रातरुत्थाय सहि तीर्थ फलम् लभेत् यो नश्येत् कवचम् देहे तस्य विघ्नम् न क्वचित् भूत प्रेत पिशाचेभ्यो भयं तस्य न विद्यते शृणु देवी प्रवक्ष्यामि कवचम् सर्वसिद्धिदम् पठित्वा पाठयित्वा च नरो मुच्येत संकटात् अज्ञात्वा कवचम् देवी दुर्गा मंत्रम् च यो जपेत् स नाप्नोति फलम् तस्य परम् च नरकम् व्रजेत् इदम् गुह्यतम् देवी कवचम् तव कथ्यते गोपनीयम् प्रयत्नेन सावधानवधारय उमा देवी शिरः पातु ललाटे शूलधारिणी चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी सुगंधा नासिके पातु वदनम सर्वधारिणी जिह्वां च चंडिका देवी ग्रीवां सौभद्रिका तथा अशोकवासिनी चेतो दबाहु वज्रधारिणी कंठं पातु महावाणी जगन माता स्तनद्वयं हृदयं ललिता देवी उदरं सिंहवाहिनी कटिं भगवती देवी दावूरु विंध्यवासिनी महाबला च जंगे दे पादो भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोस्तुते इत्येतत् कवचम् देवी महाविद्या फलप्रद यः पठेत् प्रातरुत्थाय सहि तीर्थ फलम् लभेत् यो नश्येत् कवचम् देहे तस्य विघ्नम् न क्वचित् भूत प्रेत पिशाचेभ्यो भयं तस्य न विद्यते शृणु देवी प्रवक्ष्यामि कवचम् सर्वसिद्धिदम् पठित्वा पाठयित्वा च नरो मुच्येत संकटात् अज्ञात्वा कवचम् देवी दुर्गा मंत्रम् च यो जपेत् स नाप्नोति फलम् तस्य परम् च नरकम् व्रजेत् इदम् गुह्यतम् देवी कवचम् तव कथ्यते गोपनीयम् प्रयत्नेन सावधानवधारय उमा देवी शिरः पातु ललाटे शूलधारिणी चक्षुशीखे चरी पातु कर्णो चत्वरवासिनी सुगंधा नासिके पातु वदनम् सर्वधारिणी जिह्वां च चंडिका देवी ग्रीवां सौभद्रिका तथा अशोकवासिनी चेतो दबाहु वज्रधारिणी कंठं पातु महावाणी जगन माता स्तनद्वयं हृदयं ललिता देवी उदरं सिंहवाहिनी कटिं भगवती देवी दावूरु विंध्यवासिनी महाबला च जंगे दे पादो भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोस्तुते इत्येतत् कवचम् देवी महाविद्या फलप्रद यः पठेत् प्रातरुत्थाय सहि तीर्थ फलम् लभेत् यो नश्येत् कवचम् देहे तस्य विघ्नम् न क्वचित् भूत प्रेत पिशाचेभ्यो भयं तस्य न विद्यते इति श्री कुब्जिका तंत्रे दुर्गा कवचम् सम्पूर्णम्।